ो गीत पारायणमुयुटक मुन्दु पठन श्लोकमुल व्यासं वसिष्ठानाद्वारं शक्ते पौत्रामकल्मषं पराशरात्मजं वन्दे सुखातातं तपोनिधिं अजादुर्वातनो ब्रह्मादिवाहोरवरो हरि अपालालोचना शम्भो भगवान् रायणं संयज्ञाया कलापेन महाता भारतीन च उपाबृन्दितवेदाय नमो व्यासाय विष्णवे सारद्यार्जुनशादौ कूर्मा गीता मृदं ददो लोकात्रयोककाराय तस्मै कृष्णात्मने नमः प्रपन्ना पारिजाताय वेत्रतोत्रैकपानये ज्ञानमुद्राय कृष्णाय गृहे नमः कला कमला निदर्शितात्रमुद्रा परीकलिपोर्णनपर्षपर्षचूडा इतारा करा गृहीतवेत्रतोत्रो मम रुद्धिसन्निधिमातनौ तु सौरी आत्मे कृत्वा कमिपि जानुनैकैकधिष्ठा पत्यास्तापं प्रणयरजोषा शक्तुषावेक्षमाणं सौवेतोत्रं करसरजेसे दक्षिणे ज्ञानमुद्रा मा विभ्रोणो रदा मदिवसा पातुना सुतवेषा कृष्णं कमलपद्राक्षं पुण्यश्रवणकीर्तनं वासुदेवं जगद्योनिं नौमि नारायणं हरिं कृष्णाय यादवेन्द्राय ज्ञानमुद्राय योगिनी नादाय रुक्मिणीशाय नमो वेदान्तवेदिनी ॐ श्रीकृष्णपरब्रह्मणे नमः श्रीमद्भगवद्गीता हरिहरि ओं तत्सों ॐ श्रीमद्भगवद्गीता പാരായണം സമ്പൂർണ്ണം